श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डः 38 सर्गः वायसवृत्तान्तकथनं। ततः सा कपिशार्दूलस्थेन वाक्येन हर्षितः सीतामुवाच तच्छ्रुत्वा वाक्यं वाक्यविशारदः युक्तरूपं त्वया देवी भासितं शुभदर्शने सदृशं स्वस्त्रीभावस्य साध्वीनां विनयस्य च स्त्रीत्वन्नात्वं समर्थासि सागरं व्यतिवर्तितुं मामधिष्ठाय विस्तीर्णं शतयोजनमायतं द्वितीयं कारणं यच्छव ब्रवीषीम विनयान्विते रामादन्यस्य नार्हामि संस्पर्शमिति जानकी एतत्ते देवि सदृशं पत्न्यास्तस्य महात्मनः काह्यन्या त्वामृते देवी ब्रूयाद्वचनमीदृशं श्रोष्यते चैव काकुत्स्थः सर्वं निरवशेषतः चेष्टितं यत्त्वया देवी भासितं च ममाग्रतः कारणैर्बहुभिर्देवी रामप्रियचिकीर्षया स्नेहप्रस्कन्नमनसा मयैतत्समुदीरितं लङ्काया दुष्प्रवेशत्वादुस्तरस्त्वान्महोदधेः सामर्थ्यादात्मनश्चैव मयैतत्समुदीरितम् इच्छामि त्वां समानेतुम् अद्वैव रघुबन्धुना गुरुस्नेहेन भक्त्या च नान्यथैतदुदाहृतं यदि नोत्सहसे यातुं मया सार्धमनिन्दिते अभिज्ञानं प्रयच्छत्वं जानीयाद्राघवो हि यत् एवमुक्ता हनुमता सीता सुरसुतोपमा उवाच वचनं मन्दं बाष्पप्रग्रथिताक्षरम् इदं श्रेष्ठमभिज्ञानं ब्रूयास्त्वं तु मम प्रियं शैलस्य चित्रकूटस्य पादे पूर्वोत्तरे पुरा तापसाश्रमवासिन्याः प्राज्यमूलफलोदके तस्मिन् सिद्धाश्रिते देशे मन्दाकिन्यह्यदूरतः तस्योपवनषण्डेषु नानापुष्पसुगन्धिषु विहृत्या सलिलक्लिन्ना तवाङ्के समुपाविशम् ततो मां समायुक्तो वायसः पर्यतुण्डयत् तमहं लोष्टमुद्यम्य वारयामि स्म वायसं धारयन् स च मां काकस्तत्रैव परिलीयते न चाप्युपारमन्मांसाद्भक्षार्थी बलिभोजनः उत्कर्षन्त्यां च रशनां क्रुद्धायां मयि पक्षिणे स्रस्यमाने च वसने ततो दृष्टा त्वया ह्ययं त्वया पाहसिता चाहं क्रुद्धा संलज्जिता तथा भक्षगर्धेन काकेन दारिता त्वमुपागता आसीनस्य च ते श्रान्ता पुनरुत्सङ्गमाविशं क्रुध्यन्ती च प्रहृष्टेन त्वयाहं परिसान्त्विता बाष्पपूर्णमुखी मन्दं चक्षुषी परिमार्जति लक्षिताहं त्वया नाथा वायसेन प्रकोपिता परिश्रमात् प्रसुप्ता च राघवाङ्केऽप्यहं चिरं पर्यायेण प्रसुप्तश्च ममाङ्के भरतग्रजः स तत्र पुनरेवाथा वायसः समुपागमत् ततः सुप्तप्रबुद्धां मां राघवाङ्कात् समुत्थितां वायसः सहसागम्य विररादास्थनान्तरे पुनः पुनरुत्थोत्पत्त्या विददारा समां भृशं ततः समुक्षितो रामो मुक्तैः शोणितबिन्दुभिः वायसेना ततस्थेन बलवत् क्लिश्यमानया समया बोधितः श्रीमान् सुखसुप्तः परन्तपः समां दृष्ट्वा महाबाहुर्वितुन्नां स्तनयोस्तदा आशीविष इव क्रुद्धः श्वसन् वाक्यमभाषत केन तेनागनासोरो वीक्षतं वै सतनान्तरं
कः क्रीडति सरोषेण पञ्चवक्त्रेण भोगिना वीक्षमाणस्ततस्तं वै वायसं समुदैक्षत नखैः मामेवाभिमुखं स्थितं पुत्रः किल सशक्रस्य वायसः पततां वरः धरान्तरगतः शीघ्रं पवनस्य गतौ समः ततस्तस्मिन् महाबाहुः कोपसंवर्तिते क्षणः वायसे कृतवान् क्रूरां मतिमतां वरः सदर्भं संस्तरागृह्य ब्राह्मेणास्त्रेण योजयत् सदीप्तैव कालाग्निर्ज्वालाभिमुखो द्विजं सतं प्रदीप्तं चिक्षेपादर्भं तं वायसं प्रति ततस्तं वायसं दर्भः सोमवरेऽनुजगामतम् अनुसृप्तस्तदा काको जगामा विविधां गतिं त्राणकाम इमं लोकं सर्वं वै विचचारः सपित्रा च परित्यक्तः सुरैः सर्वैर्महर्षिभिः त्रीन् लोकान् सम्परिक्रम्य तमेव शरणं गतः सतं निपतितां भूमौ शरण्यः शरणागतं वधार्हमपि काकुत्स्थः कृपया पर्यपालयत् परिद्योनं विषण्णं च सतमायान्तमब्रवीत् मे मोघं कर्तुं शक्यं तु ब्राह्मवस्त्रं तदुच्युतं हीनस्तु दक्षिणाक्षित्वच्छरात् इत्यथ सोऽब्रवीत् ततस्तास्याक्षि काकुत्स्या हीनस्तिस्मि स्म स दक्षिणं दत्त्वा सा दक्षिणं नेत्रं प्राणेभ्यः परिरक्षितः स रामाय नमस्कृत्वा राज्ञे दशरथाय च विसृष्टस्तेन वीरेण प्रतिपेदे स्वमालयं मत्कृते काकमात्रे तु ब्रह्मास्त्रं समुदीरितं कस्माद्यो मां हरेत् तत्त्वतः क्षमसेतं महीपते सा कुरुष्व महोत्साहं कृपां मयि नरर्षभ त्वया नाथवती नाथाह्यनाथा इव दृश्यते नृशंस्यं परोर्धर्मस्त्वत्वयेव मया श्रुतः जानामि त्वां महावीर्यं महोत्साहं महाबलम् अपारमक्षोभ्यं गाम्भीर्यात् सागरोपमं भर्तारं ससमुद्राया धरण्या वासवोपमम् एवमस्त्रविदां श्रेष्ठः सत्यवान् बलवानपि किमर्थमस्त्रं रक्षस्सु न योजयसि राघव न नागा नापि गन्धर्वा नासुरा न मरुद्गणाः रामस्य समरे वेगं शक्तः समाहितुं तस्या वीर्यवतः कश्चिद्यस्ते मयि सम्भ्रमः किमर्थं नाशरैस्तीक्ष्णैः क्षयं नयति राक्षसान् भ्रातुरादेशमादाय लक्ष्मणो वा परन्तपः कस्या हेतोर्न मां वीरः परित्राति महाबलः यदि तौ पुरुषव्याघ्रौ वायुवग्निसमतेजसौ स्मरणामपि दुर्धर्षौ किमर्थं मामपेक्षतः मयैवा दुष्कृतं किञ्चिन्महदस्ति न संशयः समर्थावपि तौ यन्मां नावेक्षेते परन्तपौ वैदेह्यावचनं श्रुत्वा करुणं साश्रुभासितम् अथाब्रवीन्महातेजा हनुमन्मारुतात्मजः त्वच्छोकामिमुखो रामो देवि सत्येन मे शपे रामे दुःखाभिपन्ने च लक्ष्मणः परितप्यते कथञ्चिद्भवति दृष्ट्वा न कालः परिशोचितुम् इमं मुहूर्तं दुःखानां द्रक्ष्यस्यन्तमनिन्दते तावुभौ पुरुषव्याघ्रौ राजपुत्रौ महाबलौ त्वद्दर्शनकृतोत्साहौ लङ्कां भस्मीकरिष्यतः हत्वा च समरे क्रूरं रावणं सह बान्धवं राघवस्त्वां विशालाक्षी नेष्यति स्वां पुरीं प्रति ब्रूहि यद्राघवो वाच्यो लक्ष्मणश्च महाबलः
सुग्रीवो वापि तेजस्वी हरयोऽपि समागताः इत्युक्तवती तस्मिंश्चासीतासुरसुतोपमा उवाचाशोकसन्तप्ता हनुमन्तं प्लवङ्गमं कौसल्यालोकभर्तारं सुषुवेयं मनस्विनी तं ममार्थे सुखं पृच्छा शिरसा चाभिवादय स्रजश्च सर्वरत्नानि प्रियायाश्च वराङ्गनाः ऐश्वर्यं च विशालायां पृथिव्यामपि दुर्लभं पितरं मातरं चैव सम्मान्याभिप्रसाद्य च अनुप्रव्राजितो रामं सुमित्रा येन सुप्रजाः अनुकूल्येन धर्मात्मा त्यक्त्वा सुखमनुत्तमम् अनुगच्छति काकुत्स्थं भ्रातरं पालयन्वने सिंहस्कन्धो महाबाहुर्मनस्वी प्रियदर्शनः पितृवद्वर्तते रामे मातृवन्मां समाचरन् ह्रियमाणां तदा वीरो न तु मां वेदलक्ष्मणः वृद्धोपसेवी लक्ष्मीवान् शक्तो न बहुभाषिता राजपुत्रः प्रियः श्रेष्ठः सदृशः श्वशुरस्य मे मत्तः प्रियतरो नित्यं भ्राता रामस्य लक्ष्मणः नियुक्तो धुरि यस्यां तु तामुद्वहति वीर्यवान् यं दृष्ट्वा राघवो नैव वृत्तमार्यमनुस्मरेत् सममार्थाय कुशलं वक्तव्यो वचनान्मम मृदुर्नित्यं शुचिर्दक्षः प्रियो रामस्य लक्ष्मणः यथा हि वानरश्रेष्ठा दुःखक्षयकरो भवेत् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा राघवस्त्वत्समारम्भान् मयि रत्नपरो भवेत् इदं ब्रूयाश्च मे नाथं शूरं रामः पुनः पुनः जीवितं धारयिष्यामि मासं दशरथात्मज ऊर्ध्वं मासान्न जीवेयं सत्येनाहं ब्रवीमि ते रावणेनोपरुद्धां मां निकृत्या पापकर्मणा त्रातुमर्हसि वीरत्वं पातालादिव कौशिकीं ततो वस्त्रगतं मुक्त्वा दिव्यं चूडामणिं शुभं प्रदेयो राघवायेति सीता हनुमते ददौ प्रतिगृह्य ततो वीरो मणिरत्नमनुत्तमम् अङ्गुल्या योजयामासा न ह्यस्या प्राभवद्भुजः मणिरत्नं कपिवरः प्रतिगृह्याभिवाद्य च सीतां प्रदक्षिणं कृत्वा प्रणतः पार्श्वतः स्थितः हर्षेण महता युक्तः सीतादर्शनजेन सह हृदयेनागतो रामं शरीरेण तु निष्ठितः मणिवरमुपगृह्य तं महार्हं जनकानृपात्मजया धृतं प्रभावात् गिरिरिव पवनावधूतमुक्तः सुखितमनः प्रतिसङ्क्रमं प्रपेदे। ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे वायसवृत्तान्तकथनं नाम 38 सर्गः। अथ 39 सर्गः। हनुमत्सन्देशः। मणिं दत्त्वा ततः सीता हनुमन्तमथाब्रवीत् अभिज्ञानमभिज्ञातामेतद्रामस्य तत्त्वतः मणिं तु दृष्ट्वा रामो वै त्रयाणां संस्मरिष्यति वीरो जनन्या मम च राज्ञो दशरथस्य च स भूयस्त्वं समुत्साहा चोदितो हरिसत्तम अस्मिन् कार्यसमारम्भे प्रचिन्तय यदुत्तरम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमा तस्य चिन्तययो यत्नो दुःखक्षयकरो भवेत् हनुमन्यत्नमास्थाय दुःखक्षयकरो भव सतथेति प्रतिज्ञाया मारुतिर्भीमविक्रमः शिरसा वन्द्य वैदेहीं गमनायोपचक्रमे ज्ञात्वा सम्प्रस्थितं देवी वानरं मारुतात्मजं बाष्पगद्गदया वाचा मैथिलीवाक्यमब्रवीत् कुशलं हनुमन् भ्रूयाः सहितौ रामलक्ष्मणौ
सुग्रीवं च सहामात्यं वृद्धान् सर्वांशवानरान् भ्रूयास्त्वं वानरश्रेष्ठा कौशलं धर्मसंहितं यथा सा च महाबाहुर्मां तारयति राघवः अस्माद्दुःखाम्बुसंरोधात् त्वं समाधातुमर्हसि जीवन्ती मां यथा रामः सम्भावयति कीर्तिमान् तत्तथा हनुमान् वाचा धर्ममवाप्नुहि नित्यमुत्साहयुक्ताश्च वाचः श्रुत्वा त्वयैरिताः वर्धिष्येते दाशरथेः पौरुषं मदवाप्तये मत्सन्देशायुता वाचस्त्वतः श्रुत्वैव राघवः पराक्रमे मतिं वीरो विधिवत् संविधास्यति सीतया वचनं श्रुत्वा हनुमन्मारुतात्मजः शिरस्यञ्जलिमाधाय वाक्यमुत्तरमब्रवीत् क्षिप्रमेषति काकुत्स्थो प्रवरैर्वृतः यस्ते युधि विजित्यारीन् शोकं व्यपनयिष्यति न हि पश्यामि मर्त्रेषु नामरेष्वसुरेषु वा यस्तस्या क्षिपतो बाणान् स्थातुमुत्सहते घृतः अप्यर्कमपि पर्जन्यामपि वैवस्वतं यमं स हि सोढुं रणे शक्तस्तव हेतोर्विशेषतः स हि सागरपर्यन्तां महीं शासितुमर्हसि त्वन्निमित्तो हि रामस्य जयो जनकनन्दिनी तस्य तद्वचनं श्रुत्वा सम्यक् सत्यं सुभाषितं जानकी बहुमेनेथा वचनं चेदमब्रवीत् ततस्तं प्रस्थितं सीतामीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं सौहार्दादनुमानयत् यदि वा मन्यसे वीरावसैकाहमरिन्दम कस्मिंश्वस्त्वं वृते देशे विश्रान्तश्चो गमिष्यसि मम चैवाल्पभाग्यायाः सान्निध्यात् तव वानर अस्य शोकस्य महतो मुहूर्तं मोक्षणं भवेत् गते हि हरिशार्दूला पुनरागमनाय तु प्राणानामपि सन्देहो मम स्यान्नात्र संशयः तव दर्शनजः शोको भूयो मां परितापयेत् दुःखपरामृष्टां दीपयान्निव वानर अयं च वीरसन्देहास्तिष्ठति वा ममाग्रतः सुमहां त्वत्सहायेषु हर्यक्षेषु हरीश्वर कथं नु खलु दुष्पारं तरिष्यन्ति महोदधिं तानि हर्यर्क्षसैन्यानि तौ वा नरवारात्मजौ त्रयाणामेव भूतानां सागरस्यास्य लङ्घने शक्तिस्वाद्यैन वैनते यस्य तव वा मारुतस्य वा तदस्मिन् कार्यनिर्योगे वीरैवं दुरतिक्रमे किं पश्यसि समाधानं त्वं हि कार्यविदाम्बरः काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्ना यशस्यस्ते बलोदयः बलैः समग्रैर्यदि मां रावणं जित्य संयुगे विजयी स्वपुरीं यायात् तत्तु मे स्याद्यशस्करं शरैस्तु सङ्कुलां कृत्वा लङ्कां परबलार्दनः मां नयेद्यदि काकुत्स्थस्तस्य सदृशं भवेत् तद् यथा तस्य विक्रान्तामनुरूपं महात्मनः भवेदाहवशूरस्य तथा त्वमुपपादय तदर्थोपहितं वाक्यं सहितं हेतुसंहितं निशम्य हनुमान् शेषं वाक्यमुत्तरमब्रवीत् देवी हर्यर्क्षसैन्यानीमीश्वरः प्लवताम्बरः सुग्रीवः सत्त्वसम्पन्नस्तवार्थे कृतनिश्चयः स वानरसहस्राणां कोटिभिरभरिसंवृतः क्षिप्रमेषति वैदेही राक्षसानां निबर्हणः तस्य विक्रमसम्पन्नाः सत्त्ववन्तो महाबलाः मनःसङ्कल्पसम्पाता निदेशे हरयः स्थिताः येषां नोपरि नाधस्तान्
नति न येषां नोपरि नाधस्तान्नति सज्जते गतिः न च कर्मसु सीदन्ति महत्त्वमित तेजसः असकृत्तैर्महोत्साहैः सागरधराधर प्रदक्षिणीकृता भूमिर्वायुमार्गानुसारिभिः मद्विशिष्टाश्च तुल्याश्च सन्ति तत्र वनौकसः मत्तः प्रत्यवरः कश्चिन्नास्ति सुग्रीवसन्निधौ अहं तावदिह प्राप्तः किं पुनस्ते महाबलाः न हि प्रकृष्टा प्रेष्यन्ते हितरे जनाः तदलं परितापेन देवी शोकोऽप्यपैतु ते एकोत्पातेन ते लङ्कामेष्यन्ति हरियूथपाः मम पृष्ठगतौ तौ च चन्द्रसूर्या विवोदितौ तत्सकाशं महासत्त्वौ नृसिंहावागमिष्यतः तौ हि वीरौ नरवरौ सहितौ रामलक्ष्मणौ आगम्य नगरीं लङ्कां सायकैर्विधमिष्यतः सगणं रावणं हत्वा राघवो रघुनन्दनः त्वमादाय वरारोहे स्वपुरं प्रति यास्यति तदश्वसहि भद्रं ते भवत्वं कालकाङ्क्षिणि न चिराद्रक्षसे रामं प्रज्वलन्तमिवानलं निहते राक्षसेन्द्रेऽस्मिन् सपुत्रामात्यबान्धवे त्वं समेष्यसि रामेण शशाङ्केनेव रोहिणि क्षिप्रं त्वं देवि शोकस्यापारं यास्यसि मैथिली रावणं चैव रामेण निहतं द्रक्ष्यसे चिरात् एवमाश्वास्य वैदेहीं हनुमन्मारुतात्मजः गमनायामतिं कृत्वा वैदेहीं पुनरब्रवीत् तमरघ्निं कृतात्मानं क्षिप्रं द्रक्ष्यसि राघवं लक्ष्मणं च धनुष्पाणिं लङ्काद्वारमुपस्थितं नखदंसायुधान् वीरान् सिंहशार्दूलविक्रमान् वानरान् वारणेन्द्राभान् क्षिप्रं द्रक्ष्यसि सङ्गतान् शैलाम्बुदनिकाशानां लङ्कामलमयसानुषौ नर्दतां कपिमुख्यानामचिराश्रोष्यसि स्वनं सतो मर्मणि घोरेण ताडितो मन्मथेषुना न शर्मा लभते रामः सिंहार्दितैव द्विपः मारुदो देवि शोकेनामाभूते मनसो प्रियं शचीवा पत्या शक्रेण भर्त्रा नाधिवति ह्यसि रामाद्विशिष्ट कोऽन्योऽस्ति कश्चित् सौमित्रिणा समः अग्निमारुतकल्पौ तौ भ्रातरौ तव संश्रयौ नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो उषितेरतौ रौद्रे न ते चिरादागमनं प्रेयस्य क्षमस्व मत्सङ्गमकालमात्रं नास्मिंश्चिरं वत्स्यसि देवि देशे रक्षो गणैरुध्यशिते त्रिरौद्रौ न ते चिरादागमनं प्रियस्य क्षमस्व मत्सङ्गमकालमात्रम् ॐ तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे हनुमत्सन्देशो नाम 39 सर्गः।